यस्येया गुणगणाढ्यमपत्य मातुः सम्पूर्ण सद्गुणपदं करुणामताप्तिं नारायणं कुलपतिं शरणं भजेम। धर्मस्य उग्रभवार्णवे निगण्णोपीष्टं दिशामीत्यः सम्यक् ज्ञापयितुं करेण विलसन् मन्त्राणम् अन्येन च धन्यं दामदं महेशरजतग्रामश्रियोऽलङ्कृतिः कर्मन्तेश्वर भक्तिबन्धनवशः त्रैलोक्यपुष्टप्रभुः दातावली पाठपत्रभावनः श्रीपाणिपद्माङ्कितजागजनकः गोपालकृपया शयन्नः श्रीपाण्डुरंगो भवतु प्रसन्नः। व्यासाय भवनाशाय श्रीशाय विवराशये हृद्याय शुद्धविद्याय मध्वाय च नमो नमः। मृत्युफलं यशोधैर्यं निर्भयत्वम् अरोगतः अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणार्पणे। मुकोऽपि यत्प्रसादेन मुकुन्दशयनायते राजराजायते रिक्तः राघवेन्द्रं तमाश्रये। आपादमौलिपर्यन्तं गुरूणाम् आकृतिमस्मरेत् यतविघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। श्रीगुरुभ्यो नमः। दुबै महानगरे संस्कृत प्रभावं दृष्ट्वा महान् सन्तोषः आश्चर्यं च आसीत्। भारतमध्ये संस्कृतभाषा मृतभाषा इति ये वदन्ति ते अवश्यं दुबै महानगरम् आगच्छन्ति। पूर्वम् उन्नत विद्याभ्यासार्थं विदेशगमनम् इति भावना वर्तते। इतः परम् उन्नत संस्कृत अभ्यासार्थं विदेशगमनम् इति भवति। दुबै महानगरे बालाः बालिकाश्च संस्कृतभाषायां व्यवहारं यत् कुर्वन्ति तद् दृष्ट्वा संस्कृतस्य माधुर्यं सरलताम् अपि ज्ञातुं शक्यते। संस्कृतभाषा वस्तुतः न कठिनभाषा, अत्यंत सरल भाषा, सुंदर भाषा, सुलभ भाषा, न क्लिष्ट भाषा, मनोहर भाषा। संस्कृतं नाम भयं नास्ति। कारणं संस्कृतभाषा सर्वभाषाणां मूलं, माता। माता इति चेत् भयं नास्ति, पिता इति चेत् भयं। माता भयं नास्ति, प्रीतिः। अतः संस्कृतभाषा माता सर्वभाषाणाम्, अतः भयं नास्ति। सर्वभाषाणां मूलं संस्कृतमेव। कन्नडभाषायाः, तेलुगुभाषायाः, हिंदी भाषायाः, तमिळ भाषायाः, मलयाळी भाषायाः, गुर्जर भाषायाः, ओडिया भाषायाः, मराठी भाषायाः सर्वभाषाणां जननी संस्कृतम्। न केवलं भारतीयभाषाणां परन्तु आङ्ग्लभाषायाः अपि मूलं संस्कृतम्। संस्कृतभाषायाः पिता आङ्ग्लभाषायां फादर्, संस्कृतभाषायाः माता आङ्ग्लभाषायां मदर्, संस्कृतभाषायाः भ्राता आङ्ग्लभाषायां ब्रदर्, संस्कृतभाषायाः स्वसा आङ्ग्लभाषायां सिस्टर्, संस्कृतभाषायाः सूनुः आङ्ग्लभाषायां सन्। पिता फादर्, माता, मदर्, भ्राता, ब्रदर्, स्वसा, सिस्टर्, सूनु, सन्। समग्रम् आङ्ग्लकुटुम्बं संस्कृत भाषया उद्गतम्।
अतः संस्कृत भाषा विश्वभाषा। अन्याः भाषाः प्रादेशिकभाषाः। अस्माकं तुळु भाषा केवलं जिल्ला भाषा, उडुपी जिल्ला, दक्षिणकन्नड जिल्ला मध्ये वर्तते। कन्नड भाषा कर्नाटकमध्ये राज्यभाषा, हिंदी भाषा राष्ट्रभाषा, आंग्ल भाषा अंतर्राष्ट्रीय भाषा, संस्कृत भाषा अंतर्लोकीय भाषा, परलोके अपि संस्कृतं वर्तते, देवलोके संस्कृतं वर्तते। अतः यदि स्वर्गगमन अपेक्षा वर्तते संस्कृत भाषा आवश्यकी। संस्कृत भाषा यदि नास्ति स्वर्गलोकस्य वीसा नास्ति। अतः संस्कृत भाषया एव जीवनं सार्थकम्। यथा स्वर्ग प्राप्त्या जीवनं सार्थकं भवति, स्वर्ग प्राप्त्यर्थं संस्कृतम् आवश्यकम्। अतः संस्कृत भाषया जीवनं सार्थकं भवति, अर्थपूर्णं भवति। अतः संस्कृत भाषा मूलभूत आवश्यकी भाषा। यथा फंडामेंटल राइट्स, फंडामेंटल रिक्वायरमेंट, तथा मूलभूत आवश्यकतायां संस्कृत भाषा वर्तते। अतः संस्कृत भाषा विश्वभाषा भवति। देवानां सम्भाषणं संस्कृत भाषया। यदि संस्कृतं नास्ति, देवसम्भाषणसमये एकः पण्डितः ट्रान्स्लेटर् आवश्यकः। यतः संस्कृतं वर्तते डैरेक्ट् सम्भाषणं कर्तुम्। अतः देव अनुग्रह प्राप्त्यर्थं संस्कृत भाषा मूलतः। अस्माभिः पूजा, होम हवनादिकं सर्वं संस्कृत भाषायां क्रियते, न तु इंग्लिश भाषायाम्। इंद्राय स्वाहा इत्यादि संस्कृत भाषायामेव क्रियते, न तु इंग्लिश भाषायाम्। अतः संस्कृत भाषा देवभाषा, वेदभाषा, पवित्र भाषा। सर्वे वेदाः, सर्वे ग्रन्थाः, भगवद्गीता, भागवतं, पुराणानि, एवं ब्रह्मसूत्राणि, उपनिषदः सर्वे अपि संस्कृतभाषायां सन्ति। भगवान् श्रीकृष्णः अर्जुनाय गीतोपदेशं संस्कृतभाषायां दत्तवान्। भगवद्गीता अर्जुनतः भगवान्तः नास्ति। अर्जुन उवाच, भगवान् उवाच। हिंदी भाषायां नास्ति, संस्कृत भाषायां नास्ति। अतः देवभाषायां संस्कृतं वर्तते। संस्कृत भाषा व्यवहारेण न केवलं व्यवहारः, परन्तु अस्माकं अकौण्ट् मध्ये पुण्यमपि आगच्छति। एकः शब्दः सुष्ठु प्रयुक्तः स्वर्गे लोके कामधुक् भवति। यदि संस्कृत भाषा ज्ञानं वर्तते, देवाः आगत्य शेक् हैण्ड् कुर्वन्ति इति हस्तलाघवम्। यदि संस्कृत पंडितः, देवाः आगत्य हस्तलाघवम्। अतः संस्कृत भाषा बहुश्रेष्ठ भाषा, सुसंस्कृत भाषा, वैज्ञानिक भाषा। इदानीं कंप्यूटर् यन्त्रस्य अत्यंत प्रिय भाषा संस्कृत भाषा। अतः वैज्ञानिक भाषा एव पुण्यप्रद भाषा, देवभाषा, वैज्ञानिक भाषा एवं सहज भाषा। संस्कृत भाषा व्यवहारेण वाक्शुद्धिः भवति, स्पष्ट भाषा। यदि वागिन्द्रियं सम्यक् नास्ति, संस्कृत भाषा प्रयोगः न। यदि वागिन्द्रियं सम्यक् नास्ति, इंग्लिश भाषा सम्यक्। अस्पष्टता, इंग्लिश भाषायां यदि बहु अस्पष्टता वर्तते, हाई इंग्लिश भवति। यदि स्पष्टता वर्तते तर्हि हाई संस्कृतं। संस्कृत भाषायाः स्पष्टता आवश्यकी। वागिन्द्रियं यदि समर्थं वर्तते तदानीं संस्कृत भाषा। यदि वागिन्द्रियं समर्थं नास्ति तदानीं इंग्लिश भाषा।
अतः सुस्पष्ट इंद्रियं संस्कृत भाषया। अतः यदि वैद्यानामपि वागिन्द्रिय सम्यक्करणार्थं संस्कृत भाषा प्रयोगः यदि क्रियते सम्यक् भवति। अतः संस्कृत भाषा संस्कारयुक्त भाषा। संस्कृत शब्दस्य अर्थः संस्कारयुक्त इति। अन्य भाषाणां टैटल मध्ये मीनिंग नास्ति। कन्नड शब्दस्य मीनिंग नास्ति, तेलुगु शब्दस्य मीनिंग नास्ति, संस्कृत शब्दस्य मीनिंग वर्तते, इंग्लिश शब्दस्य मीनिंग नास्ति। संस्कृत शब्दः यौगिकः शब्दः संस्कारयुक्तः, न तु टैटल। संस्कृत शब्दः न तु टैटल परन्तु अर्थः संस्कारयुक्त भाषा, न तु सांकेतिक भाषा। अत्यन्तं वैज्ञानिक विषयः संस्कृत भाषा शब्दानां वस्तूनां च साक्षात् संबन्धः वर्तते। औत्सर्गिकः संबन्धः। शास्त्रेषु इदम् उक्तं संस्कृत भाषाणां वस्तूनां च साक्षात् संबन्धः वर्तते। उदाहरणं यदि कलशम् इति उच्यते, कलश शब्दस्य वैब्रेशन् कलश वस्तुनि भवति। यदि पाट् इति उच्यते वैब्रेशन् न भवति। एकमेव वस्तु यदि कलश शब्देन उच्यते तादृश वैब्रेशन् सम्बन्धः वस्तुनः भवति। यदि अन्य भाषायाम् उच्यते सांकेतिक भाषायां वस्तु सम्बन्धः शब्दस्य न भवति। औत्पत्तिकस्तु सम्बन्धः संस्कृत भाषा शब्दानाम्। अतः अत्यन्तम् आश्चर्यं। संस्कृत भाषायां यदि आर्डर् क्रियते स्पन्दनं भवति। यदि अन्य भाषायाम् आदेशः क्रियते वस्तुनः स्पन्दनं न भवति, केवलं ज्ञानमेव भवति, न तु स्पन्दनम्। अतः संस्कृत भाषा शब्दः अत्यंत सहज शब्दः वस्तूनाम्। औत्पत्तिकस्तु सम्बन्धः न तु सांकेतिकः। अन्याः भाषाः सांकेतिक भाषाः, परिवर्तन भाषाः। संस्कृत भाषा 5,000 वर्षात् पूर्वं या भाषा आसीत् सैव भाषा इदानीं वर्तते। भगवान् यादृश संस्कृत भाषायां गीतोपदेशं कृतवान् स एव शब्दः इदानीं वर्तते। परन्तु आङ्ग्लभाषायां 10 वर्षात् पूर्वम् आङ्ग्लभाषा अन्या, इदानीम् आङ्ग्लभाषा अन्या, इंडियन इंग्लिश अन्या, ब्रिटिश इंग्लिश अन्या, अमेरिकन इंग्लिश अन्या। आङ्ग्लभाषा प्रतिदिनं व्यत्यासः। सर्वभाषाणां शब्दं चौर्यं करोति। आङ्ग्लभाषायां ये शब्दाः वर्तन्ते तद् अपहृतशब्दाः। कन्नडभाषायाम् अपि शब्दाः सन्ति। कन्नडभाषायां मारुकट्टे इति वर्तते, आङ्ग्लभाषायां मार्केट् इति अस्ति। संस्कृतभाषायां कर्म इति वर्तते, आङ्ग्लभाषायां कर्म इति आगतः। संस्कृतभाषायाम् अवतारः इति, आङ्ग्लभाषायाम् अवतारः। आङ्ग्लभाषा अन्यभाषाणां शब्दम् अपहरणं करोति, चौर्यं। संस्कृतभाषायां यः कोऽपि शब्दः अन्यभाषया नागतः। सर्वे शब्दाः ओरिजिनल् शब्दाः, सर्वे शब्दाः मूलशब्दाः, न तु अन्यभाषया आगताः। अतः संस्कारयुक्त भाषा, सहज भाषा संस्कृत भाषा, नियमबद्ध भाषा। आंग्ल भाषायां नियम एव न, रूल् एव न। पूर्वं वै गो यू, नौ यू, ओन्ली ए आर् ई आर्, नौ ओन्ली आर्। आंग्ल भाषायां एक्स्प्लनेशन् नास्ति। PUT फुट्, CUT कट्। कारणं किं? देव एव कारणं, न तु कारणं। वर्ल्ड WORLD L silent. If L silent is कुतः प्रयोगः कर्तव्यः? सैलेंट शब्दस्य प्रयोगः कुतः, उपयोगः कुतः?
आङ्ग्लभाषायाम् एक्स्प्लनेशन् नास्ति, मीनिङ्ग् नास्ति। संस्कृतभाषायां प्रतिशब्दस्य अर्थः, च इत्यस्य अर्थः, ध्वनेः अर्थः वर्तते, उदात्त अनुदात्तस्य अर्थः वर्तते, स्वरस्य अर्थः वर्तते, प्रतिशब्दम् अर्थपूर्णम्। अतः संस्कृतभाषा संस्कारयुक्तभाषा, अत्यंत संस्कारदायक भाषा, संस्कारयुक्त भाषा, व्याकरणबद्ध भाषा। तादृश संस्कृत भाषा शाश्वत भाषा, नित्य भाषा, चेंज न भवति। वेदभाषा इदानीमपि एक एव भवति, परन्तु आङ्ग्लभाषा, कैलिफोर्निया इंग्लिश इज डिफरेंट, ब्रिटिश इंग्लिश इज डिफरेंट, मीनिंग इज डिफरेंट, एवरीथिंग इज डिफरेंट। संस्कृत भाषा अमेरिका मध्ये का भाषा, भारत मध्ये का भाषा, दुबई मध्ये एव भाषा। अतः संस्कृत भाषा अत्यंत समर्पक भाषा, श्रेष्ठ भाषा वर्तते इति परिज्ञानम् आवश्यकं वर्तते। संस्कृत भाषायां पुण्यं वर्तते, आङ्ग्लभाषायां पुण्यं नास्ति। आङ्ग्लभाषायां पापं वर्तते, सिन् इति शब्दः वर्तते, पुण्यशब्दस्य शब्दः एव, पर्यायशब्दः। पापशब्दस्य पर्यायशब्दः वर्तते सिन् इति, पुण्यशब्दस्य पर्यायशब्दः कः? अत्यन्तम् आवश्यकं पुण्यं, तादृशपुण्यस्य शब्द एव आङ्ग्लभाषायां। पापं न आवश्यकं, परन्तु पापं शब्दस्य शब्दः वर्तते सिन् इति, पुण्यस्य शब्द एव। अतः संस्कृतभाषा श्रेष्ठ भाषा, सर्वश्रेष्ठ भाषा, पुण्यप्रद भाषा, सर्वभाषाणां मूलं संस्कृतम्। अतः संस्कृतभाषायाः प्रभावः सार्वत्रिकः, सर्वभाषासु प्रभावः वर्तते। तादृशप्रभावस्य परिगणनं न क्रियते। यदि परिगणनं क्रियते संस्कृतभाषायाः महत्त्वं ज्ञायते। अद्य संस्कृतभाषया जीवनमौल्यं किम् इति विषयः दत्तः। पूर्वम् उक्तं 15 निमेषपर्यन्तं संस्कृतभाषायां, तदनन्तरं कन्नडभाषायाम्। अहं सम्पूर्णतया संस्कृतभाषायामेव वदामि। कारणं संस्कृतभाषा सार्वत्रिकभाषा। यदि कन्नडभाषायां पाठनं क्रियते, मलयाळभाषायां तेलुगुभाषाणां परिज्ञानं न भवति। अतः सर्वत्र व्याप्तभाषा संस्कृतभाषा। संस्कृतभाषा एव जीवनमौल्यविषये अपि अहं वक्तुम् उत्सुकः अस्मि। संस्कृतभाषा एव जीवनमौल्यदात्री भाषा। संस्कृतभाषायां समस्तमौल्यग्रन्थाः सन्ति। ये भगवद्गीता, भागवतम् इत्यादि जीवनमौल्यप्रतिपादक शास्त्राणि सन्ति, सर्वं शास्त्रं संस्कृतभाषायां वर्तते। अतः यदि जीवनमौल्यपरिज्ञानम् आवश्यकं, संस्कृतभाषा आवश्यकी। संस्कृतं विना संस्कृतिश्च नास्ति। संस्कृतं संस्कृतिः एक एव शब्दः। संस्कृतमिति नपुंसकलिङ्गशब्दः, संस्कृतिः इति स्त्रीलिङ्गशब्दः। अतः यदि संस्कृतिः आवश्यकी, संस्कृतम् आवश्यकम्। यदि संस्कृतम् आवश्यकं, संस्कृतिः आवश्यकी। अतः संस्कृति प्रतिपादक भाषा संस्कृतभाषा। संस्कृतभाषयैव जीवनमूल्यं सिद्धं भवति। संस्कृतभाषायां यत् अनुशासनं वर्तते उपनिषत्, मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव, अतिथिदेवो भव, एतत्तु जीवनमौल्यं। यदि मातापितॄणां पूज्यभावना वर्तते, तदानीं जीवने सार्थक्यं भवति। यदि मातापितॄणां पूज्यभावना नास्ति, यदि माता त्वं किं, त्वमपि मत्सदृशा इति भावना भवति, तदानीं परस्परं प्रीतिविश्वासः न भवति। यदि मातृदेवो भव,
पितृदेवो भव इति मौल्यं संलग्नं भवति तदानीं गौरवं भवति, परस्परस्नेहः भवति, जीवने कुटुम्बे सामरस्यं भवति, सर्वत्र अभिवृद्धिः भवति, शान्तिः भवति। इदानीं कुटुम्बमध्ये सामरस्यस्य न्यूनता वर्तते। कारणं किं? गौरवं न्यूनं। मातृविषये, पितृविषये, गुरुविषये गौरवं न्यूनं भवति। अतः सामरस्यं शान्तिः न। अस्माकं गुरुकुले पाठात् पूर्वं गुरोः गौरवं, गुरुपूजा कर्तव्या। इदानीं कालेज् मध्ये यदि गुरुः पाठं करोति, शिष्यः वदति डोंट कम टू माय मैटर, यू डू योर वर्क। शिष्यः वदति नो सम्बन्धः नास्ति, गुरुः तत् कार्यं करोतु, मम विषये न गच्छति। तत्र गुरुशिष्य मध्ये तत्र भावना एव नास्ति, केवलं व्यापारः। अतः तादृश शिक्षणेन मौलिकवृद्धिः न भवति। विद्या ददाति विनयं, विनयात् याति पात्रतां, पात्रत्वात् धनमाप्नोति, धनात् धर्मं, ततः सुखम्। विद्यायाः उद्देशः विनयः। विद्यावानिति कदा ज्ञानं भवति? यदि विनयशाली वर्तते तर्हि विद्यावान्। यदि अहंकारी वर्तते मूर्खः। अतः विद्या विनयेन भवति, विनयः गुरु गौरवेण भवति। यदि गौरवमेव नास्ति, विनयः नास्ति। अतः गौरव प्रतिपादक भाषा संस्कृत भाषा। संस्कृत संस्कृतिः गुरोः देव समानता, मातुः देव समानता, पितुः देव समानता। यदि भावना भवति तदानीं सर्वत्र प्रीतिः, गौरवं, वृद्धिः, शान्तिः भवति। यदि गौरवमेव नास्ति, सर्वत्र द्वेषः भवति, युद्धं भवति, कलहः भवति, डैवर्स् भवति, सर्वत्र प्राब्लम् भवति। अतः संस्कृतभाषा अध्ययनेन विनयः एवं गौरवं, पूज्यता, भक्तिः, श्रद्धा इत्यादिकम् अभिवृद्धं भवति। भगवद्गीतायां कृष्णः वदति ईश्वरः सर्वभूतानां हृद्देशे अर्जुन तिष्ठति। शास्त्रं वदति सर्वेषां हृदये भगवान् वर्तते। यदि एतादृशी भावना दृढा भवति, सर्वेषां दर्शनेन भगवद्दर्शन तृप्तिः भवति। प्रति व्यक्तिः देवमन्दिरम्। यदि प्रति व्यक्तिः देवमन्दिरं भवति, देवमन्दिरदर्शनेन यत् गौरवं भवति तत् सर्वत्र पुरुषेषु सर्वत्र जनेषु भवति। अतः संस्कृतभाषायाम् एतादृशं मौल्यं प्रतिपादितं। सर्वे जनाः भगवत् मन्दिराणि, देवालयाः। अन्यभाषायाम् एतादृशी कल्पना एव नास्ति। केवलं संस्कृतभाषायां पूज्यता भावना, गौरवभावना, भगवद्दर्शनम् एतादृशं सर्वं संस्कृतिः संस्कृतभाषायामेव वर्तते। अतः संस्कृतभाषा जीवनमौल्यप्रतिपादिका भाषा, जीवनशान्तिप्रतिपादिका भाषा। अत एव वेदपारायण अन्ते ओम शांति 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 इति उच्यते। अन्ते ओम सुखं सुखं सुखम् इति न उच्यते। केवलं शांतिः शांतिः शांतिः। अथवा ओम प्लेजर प्लेजर प्लेजर, एंजॉय एंजॉय एंजॉय, नो, परंतु शांतिः शांतिः शांतिः। अतः यदि जीवने शांतिः आवश्यकी,
तृप्तिः आवश्यकी, यदि परस्पर प्रीतिः आवश्यकी, संस्कृतसन्देशः आवश्यकः, संस्कृतसंस्कृतिः आवश्यकी। तदर्थं संस्कृतभाषायाः रक्षणं प्रवर्धनम् अत्यन्तम् आवश्यकं वर्तते। संस्कृतभाषाप्रचारेण न केवलं भाषाप्रचारः परन्तु मौल्यप्रचारः भवति। संस्कृतभाषाप्रचारेण न केवलं मौल्यप्रचारः परन्तु शान्तिप्रचारश्च भवति। सर्वेषां जनानां शान्तिः समृद्धिः भवति। यदि द्वेषः सर्वत्र भवति, अटम्बं भवति, युद्धं भवति, सर्वत्र नाशः भवति। अतः द्वेषस्य अपनोदनार्थं, टेररिसम् अपनोदनार्थं शान्तिः आवश्यकी, प्रीतिः आवश्यकी। प्रीति उत्पादनार्थं संस्कृतभाषा अत्यन्तम् आवश्यकी वर्तते। अतः संस्कृतभाषाप्रचारेण जीवनमूल्यवृद्धिः एवं संस्कृतिवृद्धिश्च भवति इति अत्यन्तं सुस्पष्टं वर्तते। तदर्थं संस्कृतभाषाप्रचारः सर्वत्र आवश्यकः वर्तते। तादृशं श्रेष्ठं कार्यं संस्कृतभारती संस्थया क्रियते इति महत् प्रमोदस्थानं वर्तते। एवं FOI Friends of India also एतादृश इंडिया प्रचारः इंडिया शब्दवत् अपि भारत शब्दः श्रेष्ठः वर्तते। तादृश भारत शब्देन भारत नाम्ना भारतीय संस्कृतेः प्रचारः यदि सर्वत्र भवति तदानीं जगति समृद्धिः भवति। मया सर्वत्र प्रतिपाद्यते जगति एकमेव राष्ट्रं शान्तिप्रतिपादकं तत् भारतमेव। अन्यानि सर्वाणि राष्ट्राणि युद्धं कृतवन्तः। अमेरिका देशः प्रतिवर्षं युद्धं करोति, अटैक् करोति, आक्रमणं करोति। चैना आक्रमणं करोति, पाकिस्तानम् आक्रमणं करोति। कदापि भारतम् अन्यदेशस्य उपरि आक्रमणम् एकदापि न कृतम्। अतः शान्तिप्रतिपादन अधिकारः भारतदेशस्य वर्तते। कदापि आक्रमणं न कृतवान्। अतः बलिष्ठं भारतं शान्तिप्रतिपादनं। भारतं बलिष्ठं वर्तते परन्तु आक्रमणं न करोति। अन्यानि राष्ट्राणि प्रतिवर्षम् आक्रमणं कुर्वन्ति। अतः तेषां शान्तिप्रतिपादन अधिकारः नास्ति। जगति शान्तिस्थापकं धर्मसंस्थापकं राष्ट्रं भारतमेव। तादृशराष्ट्रस्य प्रधानभाषा संस्कृतभाषा। संस्कृतभाषाप्रचारेण सर्वत्र शान्तिप्रचारः भवति। अतः इंग्लिश भाषाप्रचारेण अर्थशास्त्रं सर्वत्र प्रसृतं भवति, एकोनॉमिक्। संस्कृतभाषाप्रचारेण शास्त्रार्थः सर्वत्र प्रचारः प्रसृतः। अतः शास्त्रसन्देशः शान्तिसन्देशः अर्थशास्त्रेणापि श्रेष्ठः वर्तते। तादृशशास्त्रार्थप्रसारार्थं शान्तिप्रसारार्थं जीवनमौल्यप्रसारार्थम् एवं पुण्यसमृद्ध्यर्थं सर्वत्र सामरस्य स्थापनार्थं संस्कृतभाषाप्रचारः लोके सर्वत्र आवश्यकः वर्तते। तादृशकार्यं यदि भवति तदानीं सर्वत्र समृद्धं भवति। अन्यच्च संस्कृतभाषा अध्ययनेन सर्वभाषा अध्ययनं सुकरं भवति। सर्वभाषा अध्ययनस्य सुकरता संस्कृतभाषा अध्ययनेन भवति। लण्डन् मध्ये हिब्रू भाषा माध्यमशाला संस्कृतभाषा माध्यमशाला इति परिवर्तिता। मया पृष्टं कारणं किम्? तत्र शाला मुख्यस्थाः उक्तवन्तः हिब्रू भाषा अध्ययनेनापि संस्कृतभाषा अध्ययनेन जागतिकभाषा अध्ययनं सुलभं भवति इति कारणेन वयं व्यत्यासं कृतवन्तः इति लण्डन् मध्ये उक्तवन्तः। आस्ट्रेलिया मध्ये संस्कृतमाध्यमशालां गतं, तत्रापि एवम् उक्तवन्तः।
अतः संस्कृतभाषा अध्ययनेन सर्वभाषाणाम् अध्ययनं सुलभं भवति। अहमेव दृष्टान्तः। मया 37 वर्षपर्यन्तम् आङ्ग्लभाषा नाधीता, केवलं संस्कृतभाषा अधीता। तदनन्तरं 37 वर्षानन्तरम् इदानीम् अहम् आङ्ग्लभाषायां व्यवहारं कर्तुं सर्वत्र अहं शक्तः अस्मि। विश्वसंस्थायां जनरल असेंब्ली मध्ये अपि आङ्ग्लभाषायाम् अहं प्रभाषणं कृतवान्। सर्वत्र आङ्ग्लभाषा अध्ययनं संस्कृतभाषा अध्ययनेन सुकरं सुलभम् आसीत् इति ममापि अनुभवः वर्तते। अतः संस्कृतभाषा अध्ययनार्थं वयपरिमितिः नास्ति, सर्वे अपि संस्कृतज्ञाः भवन्तु। सर्वभाषा अध्ययनं सुलभं भवति। विश्वभाषा अध्ययनेन विश्वस्मिन् शान्तिः भवति, दैवानुग्रहश्च भवति, पुण्यं च भवति इति संस्कृतभाषाप्रचारः अत्यन्तम् आवश्यकः। तादृशभाषाप्रचारं दुबै महानगरमध्ये दृष्ट्वा अत्यन्तं सन्तोषः आसीत्। अत्र बिल्वा स्कूल् यत् वर्तते, श्रीमध्वाचार्याः उक्तवन्तः बिल्वमङ्गलः साधुः इति। एतत् वाक्यं श्रीमध्वाचार्याणां वाक्यं। केवलम् अनेकग्रन्थरचनां कृतवन्तः। एकस्मिन् ग्रन्थे एकं वाक्यं रचितवन्तः। केवलं वाक्यम्, एकमेव वाक्यं, बिल्वमङ्गलः साधुः। अस्माकं तादृश वाक्यस्य अर्थः नासीत्। इदानीं दुबै मध्ये तस्य अर्थः ज्ञातः। बिल्वस्तूलु इति साधुः भवति। अत्र भारतमध्ये आङ्ग्लशीर्षिकां ददति, लिटिल रॉक, ग्रीन स्कूल, व्याली स्कूल। परन्तु अत्र संस्कृतशीर्षिका वर्तते बिल्वा स्कूल इति। एतत् अत्यन्तं श्रेष्ठं तादृश बिल्वा स्कूल द्वारा, संस्कृतभारती द्वारा एवं FOI द्वारा अस्माकं भारतीयसंस्कृतेः संस्कृतस्य विशेषप्रचारः भवतु इति अहं भगवन्तं श्रीकृष्णं सम्प्रार्थ्य उडुपि श्रीकृष्णक्षेत्रात् सर्वत्र भक्तिप्रचारार्थं वयं विश्वस्मिन् अनेकस्तरेषु केन्द्रं स्थापितवन्तः। तत्रापि संस्कृतप्रचारं सर्वत्र अस्माकं शाखासु कृतवन्तः स्मः। कैलिफोर्निया मध्ये, एवं न्यूजर्सी मध्ये, एवं ह्यूस्टन् मध्ये, यत्र यत्र अस्माकं शाखाः सन्ति सर्वत्र जगति आस्ट्रेलिया मध्ये प्रतिदिनं संस्कृतप्रचारः एवं भक्तिप्रचारः अस्माभिः क्रियते। तादृशसंस्कृतप्रचारः संस्कृतभारती द्वारा अपि क्रियते इति दृष्ट्वा श्रुत्वा च महान् सन्तोषः। सर्वेपि बालाः बालिकाः सहजरूपेण संस्कृतभाषायां यथा व्यवहारं कृतवन्तः तद्दृष्ट्वा महान् सन्तोषः सञ्जातः। अतः पेरेण्ट् जनाः बालानां बालिकानां संस्कृतभाषा अध्ययनम् अत्यन्तम् आवश्यकम् इति मत्वा तादृश अध्ययनं कारयन्तु इति इदानीं सन्दर्भे उक्त्वा पुनः श्रीकृष्णानुग्रहं सर्वेषां सम्प्रार्थ्य विरमामि।